सकलापनुहपयामि दिव्यश्री चन्दनं हपयामि गन्धद्वारानुष्टाङ्गरीष्णीं ईश्वरीकं सर्वभूतानेश्यं दिव्यश्री चन्दनं हपयामि अहिर्यभोगैः पर्येति बाहुं ध्यायाहेतिं परिपालमानः आन्मुखाग्निमदः सुमङ्गहोताकोभार्जनस्येत्वायादात्मना मनोप्यकरापुनःप्य पुष्पैः पूजयित्वा सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णिकाय नमः लम्बोदराय नमः विकटाय नमः विघ्नराजाय नमः धूमकेतवे नमः गणाध्यक्षाय नमः बालचन्द्राय नमः हेरम्बाय नमः स्कन्दपूर्वजाय नमः केतवे नमः गणाध्यक्षाय नमः बालचन्द्राय नमः गव्यभोक्त्रे नमः गर्जाधन्यताय नमः गरिष्ठाय नमः गर्भिदे नमः गर्वहराय नमः गरडिभूषणाय नमः महादेवताभ्यः पुष्पं समर्पयामि धूपं प्रत्यभवेदिपेर्नानागन्धैस्मितम् आघ्रे सर्वदेवानां धूपोऽयमनुमाग्रावयित्वा धूपान्तरं साक्षात् विष्णादीपनं च दिशोदश दाल्महपयामि नैवेद्यं निवेदयित्वा रोक्षापरिहित्य आसाद्य अमृतमस्तु अस्मिन् गणापते नमः रोक्षां तदन्त्वा सत्येन परिहिञ्चामि अमृतमस्तु ॐ प्राणाय स्वाहा अपानाय स्वाहा ज्ञानाय स्वाहा उदानाय समानाय स्वाहा ब्रह्मणे स्वाहा मध्यमर्पयामि उत्तरापोषमर्पयामि हस्तौ प्रक्षालयामि कालौ प्रक्षालयामि मुखं प्रक्षालयामि नैवेद्यं हपयित्वा ताम्बूलक्ष्मापयामि भोगिपरैश्च नागवल्लीहितं भुक्ता च यज्ञवाकं मधो पूर्णं दधाति मधव्यासानीति एकथा ब्रह्मणो वहति एकहैव यमानः आयस्ते दधाति आनन्दकर्पूरं गरडीरापयामि नीराजनानन्दं स्थापयामि नमः ॐ तत्सायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ गुरो नमः अन्तःस्थितभूतेषु गुहायां विश्वमूर्तिषु न यज्ञस्तम्भकालस्तम् रुद्रस्तमं विष्णुस्तं ब्रह्मत्वं प्रजापतिः